पञ्चवक्त्रं त्रिनेत्रं मन्दारमालाकुलितालकायै कपालमालाङ्कितशेखराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय। अथैकोनत्रिंशोत्सवः। नन्दीश्वर उवाच सनत्कुमारशम्भुस्त्वावतारं परमं शृणु नभज्ञज्ञानदं कृष्णदर्शनाभयमुत्तमम्। इक्ष्वाकुप्रमुखा आसन् श्राद्धदेवसुतास्तये नभगस्तत्र नवमो नाभागस्तत्सुतः स्मृतः अम्बरीशः सुतस्तस्य विष्णुभक्तो बभूवस यस्योपरि प्रसन्नो भूद्दुर्वासा ब्रह्मभक्तितः पितामहोऽम्बरीशस्य नभगोय प्रकृतितः तच्चरित्रं शृणु मुने यस्मै ज्ञानमदात् शिवः नभगो मनुपुत्रस्तु पठनार्थं सुबुद्धिमान् चक्रे गुरुकुले वासं बहुकालं जितेन्द्रियः एतस्मिन् समये ते वै इक्ष्वाकु प्रमुखा सुता तस्मै भागमकल्प्यैव भेजुर्भागान्निधान् क्रमात् स्वं स्वं भागं गृहीत्वा ते बुभुजुराज्यमुत्तमम् अविषादमहाभागपित्रादेशात् सुबुद्धयः सपश्चादागतस्तत्र ब्रह्मचारी गुरुस्थलात् नवगोधीत्य सर्वांश्च साङ्गोपाङ्गः श्रुतिक्रमात् भ्रातॄन् विलोक्य नभगो विभक्तान् सकलान् निजान् दायार्थी प्राहतान् स्नेहादिक्ष्वाकु प्रमुखान् मुने। नभगोवाच भ्रातरो भक्तकं मह्यं दायं कृत्वा यथा तथं सर्वे विभक्ता सुप्रेत्या स्वदायार्थागता यत् तदा विस्मृतमस्माभिरिदानीं पितरं तव बिभदाम वयं भागं तं गृहाण न संशयः। तच्छ्रुत्वा भ्रातृवचनं नभगः परविस्मृतः तदोपकण्ठमागत्य पितरं समभासत। नभगोवाच हे तात भ्रातरः सर्वे त्यक्त्वा मां व्यभजंस्तते पठनार्थं गतस्ताहं ब्रह्मचारी गुरुः कुले तथागत्य मे पुष्टादायदानार्थमादरत् ते त्वामुत्तरविभागं मे तदर्थमहमागतः। नन्देश्वर उवाच तदा कर्ण्यवचस्तस्य पिता तं प्राह विस्मितः आश्वास्य श्राद्धदेव स सत्यधर्मरतं मुने। मनुरुवाच तदुक्तं मातृथास्तात प्रतारणकरं हि तत् न याहं परमं दायं सर्वथा भोगसाधनं तथापि दायभावेन दत्तोऽहं तै प्रतारिभिः तव वै जीवनोपायं वदामि शृणु तत्त्वतः सत्रमाङ्गिरसा विप्रा कुर्वन्त्यद्य सुमेधसः तत्र कर्माणि मुह्यन्ति षष्ठमः प्रति तत्र त्वं गच्छ नभगतान् सुशंसमः कवि शुक्ते त्वयि विश्वदेवैः सत्रं शुद्धं हि तद्भवित् तत्कर्मणि समाप्ते सूर्यान्तो ब्राह्मणास्तते धनं दास्यन्ति ते तुष्टा सुसत्र परिशेषितं। नन्दीश्वर उवाच तदा कर्णे पितृवाक्यं नभगः सत्यसारवान् जगाम तत्र सुप्रयत्य यत्र तत् सत्रमुत्तमम् तदाह कर्मणि मुने सत्रे तस्मिन् समानवः सुक्ते द्वै वैश्वदेवैः प्रोवाच स्पष्टतः श्री समाप्ते कर्मणि ततो विप्रा आङ्गिरसा सति तस्मै दत्त्वा ययुः स्वर्गं स्वं स्वं सत्रावशेषितं तत्तदा स्वीकरिष्यन्तं सुसत्र परिशेषितं विज्ञाय गिरिशः सद्य आविर्भूतसदूतीकृते सर्वाङ्गसुन्दर श्रीमन् पुरुषः कृष्णदर्शनः भावं समीक्षितुं भागं दातुं ज्ञानं परं सतते अथो स शङ्करः शम्भु परीक्षा कर ईश्वरः उवाचोत्तरतोऽभ्यत्य नभगं तं हि मानवम्। ईश्वर उवाच कष्टं गृह्णासि पुरुषमवेदं वास्तुकां वसु प्रेषितः केन तत्सर्वं सत्यं वद ममाग्रत। नन्दीश्वर उवाच तच्छ्रुत्वा तदवचस्तात मानवो नभगः कवि प्रत्युवाच विनीतात्मा पुरुषं कृष्णदर्शनं। नभग उवाच ममेदं ऋषिभिर्दत्तं वसुयज्ञागतं खलु कथं वारयसे मां त्वां गृह्णन्तं कृष्णदर्शन। नन्दीश्वर उवाच आकर्ण्य नभगं वाक्यमिदं सत्यमुदीरितं प्रत्युवाच प्रसन्नात्मा पुरुषः कृष्णदर्शनः। कृष्णदर्शन उवाच विवादेऽस्मिन् हि नौ तात प्रमाणं जनकस्तव याहि तं पृच्छ स ब्रूयात् तत्प्रमाणं तु सत्यतः। नन्दीश्वर उवाच तदा कर्ण्यवचस्तस्य नभगो मानवः कवि आगच्छत् पितरं प्रेत्या तदुक्तं पृष्टवान् मुने पुत्रोदितं समाकर्ण्य श्राद्धदेवः स वै मनुः स्मृत्वा शिवपदं भोजं प्राप्त स्मृतिरुवाच तं। मनुरुवाच हे तात शृणुमदवाक्यं सदैव पुरुषः शिवः तस्यैव सकलं वस्तु यज्ञप्राप्तं विशेषतः अर्ध्वरोर्वरितं वस्तु रुद्रभागः प्रकृतितः इत्यपि प्राज्ञवादो हि क्वचिज्जातस्तदिच्छया
सदैव ईश्वरः सर्वं वस्त्वरः तेन संशयः यज्ञावशिष्टं किमुत परे तस्येच्छया विभो अनुग्रहार्थमायातस्तव तद्रूपतः प्रभु तत्र त्वं गच्छ नवग प्रसन्नं कुरु सत्यतः क्षमापय स्वापराधं सुप्रणम्य स्तुतिं कुरु सर्वप्रभु स एवेषु यज्ञाधीषु किलेश्वरः विष्णुब्रह्मादयो देवा सिद्धा सर्वर्षयोऽपि तदनुग्रहतस्तात् समर्था सर्वकर्मणि किं बहुक्त्यात्मज श्रेष्ठ गच्छ तत्रासु माचिरम् प्रसादय महादेवं सर्वथा सकलेश्वरं नन्दीश्वर उवाच इत्युक्त्वा समनो श्राद्धदेवस्य तनयं द्रुतं प्रेषयामास निकटं शम्भुः सोऽपि समेत्य तं नवगस्थ प्रणम्यासु सान्दलिर्नतमस्तकः प्रोवाच सुप्रसन्नात्मा विनयेन महामति नभग उवाच यत् इतं तवेश सर्वमिह वस्तु त्रिभुवने यते इत्याह मे पिता नूनं किमु ताध्वरसु स्थितम् अजानता मया नाथ यदुक्तं तदवचो भ्रमाद् अपराधं त्वं क्षमस्व शिरसा त्वां प्रसादे इत्युक्त्वा नवगस्वते दीनदेस्तु कृताञ्जलि तुष्टावतं महेशानं कृष्णदर्शनमानतः श्राद्धदेवोऽपि विशुद्धात्मा नतकः साञ्जले सुधि तुष्टावतं ब्रह्मं नत्वा स्वापराधं क्षमापयन् एतस्मिन्नन्तरे तत्र विष्णुब्रह्मादयासुरा वासवाद्यजमाजग्मो सिद्धास्तमुनयोऽपि महोत्सवं प्रकुर्वन्तः सुकृताञ्जलयोऽखिलाः तुष्टुपुरुणतका भक्त्या सुप्रणम्य पृथक् पृथक् अथ रुद्रः प्रसन्नात्मा कृपा दृष्टा विलोक्यतान् उवाच नवगं प्रेत्य संस्मितं कृष्णदर्शन उवाच यत्ते पिता वदद्धर्म्यं वाक्यं तत्तु तथैव हि त्वयापि सत्यमुक्तं तत् साधुस्त्वं नात्र संशयः त्वं सुप्रसन्नोऽस्मि सर्वथा सुव्रतेन ते तदामि कृपया ते हि ज्ञानं ब्रह्म सनातनं महाज्ञानी भवत्वं हि स विप्रोणवगद्रुतं गृहाण वस्तुइदं सर्वं मद्दत्तं कृपयाधुना इह सर्वसुखं भुङ्क्त्वा निर्विकारं महामते सुगतिं प्राप्स्यसि त्वं हि स विप्रकृपया मम नन्दीश्वर उवाच इत्युक्त्वा तात भगवान् सरुद्र सत्यवत्सलः सर्वेषां पश्यतां तेषां तत्रैवान्तर्दधे हरः विष्णुर्ब्रह्मापि देवाद्य सर्वे ते मुनिसत्तमः स्वं स्वं धाम ययो प्रीत्या तस्यैन त्वदिशे मुदा सपुत्रः श्राद्धदेवोऽपि स्वस्थानमगमन् मुदा भुक्त्वा भोगान् सुविपुरान् स्वन्ते शिवपुरं ययौ इत्थं ते कृतितो ब्रह्मन्नवतार शिवस्य कृष्णदर्शननामा वै नभगानन्ददायकः इदमाख्यानमनघं मुक्तिप्रदं सतां पठतां शृणुतां वापि सर्वकामफलप्रदं य एतच्चरितं प्रातः सायं च स्मरते सुधी कविर्भवति मन्त्रज्ञो गतिमन्ते लभेत् परां जय जय श्री शिवमहापुराण तृतीयां शतरुद्रसंहितायां नन्दीश्वर सनत्कुमार संवादे कृष्णदर्शन शिवावतार वर्णनं नामैकोनत्रिंशत्पारायण श्रीहरे नमः कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय श्रीकृष्णाय वयं नमः श्याम सदाशिव भगवान् को जय हो। अथ त्रिंशोत्सवः नन्दीश्वर उवाच शृणुत्वं ब्रह्मपुत्राद्यावतारं परमेशितुः अवधूतेश्वराहं वै शक्रगर्भापहारकं शक्रः पुरा हि सगुरुः सर्वदेव समन्वितदर्शनं कर्तुमीशस्य कैलासमगमन् मुने अथ गुरुविन्द्रयोर्ज्ञात्वा गमनं शङ्करस्तयोः परीक्षितुं च तदभावं सुदर्शनधरतात्मनो अवधूतस्वरूपो भुन्नानालीलाकरः प्रभु दिगम्बरमहाभीमोज्ज्वलदग्निसमप्रभः शोभधूतस्वरूपो हि मार्गमारुध्य सद्गतिः लम्बमानपटः शम्भुरतिष्ठक्षोभिताकृतिः अथ तौ गुरुशक्रौ च गच्छन्तौ शिवसन्निधिम् अद्राष्टं पुरुषं भीमं मार्गमध्यद्भुताकृतिम् अथ शक्रो मुनिः प्रेषत स्वाधिकारेण दुर्मदः पुरुषं तं स्वमार्गान्तः स्थितमज्ञाय शङ्करं शक्रौ उवाच कस्त्वं दिगम्बराकारावधूत कुतागतः किन्नाम तव विख्यातं तत्त्वतो पद मे चिरं स्वस्थाने संस्थितं शम्भुः किं वान्यत्र गतोऽधुना दर्शनार्थं हि तस्याहं गच्छामि सगुरुसुरैः नन्दीश्वर उवाच सक्रीडेत्तं सप्रेष्टश्च किञ्चिन्नोवाच पुरुषः लीलागृहीतदेहः स शङ्करो मदः प्रभुः शक्रपुनरपृच्छत्तं नोवाच स दिगम्बरः अविज्ञातगतिः शम्भुर्महाकौतुककारकः पुनः पुरन्दरो पृच्छत् त्रैलोक्याधिपतिः सुराट् तुष्टिमास महायोगी महालीलाकरः स वै
इत्थं पुनः पुनः पृष्टः सक्रेण सदिगम्बरः नोवाच किञ्चित् भगवान् सकृदर्पजिगांसया अथ चुक्रोधदेवे स त्रैलोक्यैश्वर्यगर्वितः उवाच वचनं क्रोधात् तं निर्भर्त्स्य जटाधरम् इन्द्र उवाच प्रेच्यमानोऽपि रे मूढनुत्तरं दत्तवानसि अतस्त्वां हन्मि वज्रेण कस्ते त्रातास्ति दुर्मति इत्युदीर्य ततो वज्रे सन्निरीक्ष्य कुक्रुधायितम् अन्तं दिगम्बरं वज्रमुद्यतं स चकारः वज्रहस्तं च तं दृष्ट्वा शक्रं शीघ्रं सदाशिवः चकारस्तम्भनं तस्य वज्रपातस्य शङ्करः दध्रे भिक्षुस्वरूपं हि महालीलो महेश्वरः चकारस्तम्भनं तस्य वज्रपातस्य शङ्करः ततः स पुरुषः क्रुद्धः करालाक्षो भयङ्करः द्रुतमेव व्रजज्वाला तेजसा प्रदहन्निव बाहुप्रतिष्ठं भुवा मन्युनान्तसतेपति समदह्यत भोगी व मन्त्ररुद्धपराक्रमं दृष्ट्वा बृहस्पतिस्त्वेन प्रज्वलन्तं स तेजसा पुरुषं तं धियामास प्रणनाम हरं द्रुतं कृताञ्जलिपुटो भूत्वा ततो गुरुरुदारधिः दण्डवत्कौ पुनर्नत्वा प्रभुं तुष्टापभक्तितः गुरुरुवाच देवदेव महादेव शरणागतवत्सल प्रसन्नो भव गौरी स सर्वेश्वर नमोस्तुते मायया मोहिता सर्वे ब्रह्म विष्णुआदयोऽपि ते त्वां न जानन्ति तत्त्वेन जानन्ति त्वदनुग्रहात् नन्दीश्वरोवाच बृहस्पतिरिति स्तुत्वा तदा शङ्करं भ्रमुं पादैः पातयामास तस्य सैष पुरन्दरं ततस्तात् सुराचार्य कृताञ्जलिरुदारधि बृहस्पतिरुवाचेदं रसयावनतः स्तुति बृहस्पतिरुवाच दीनानाथ महादेव प्रणतं तव पादयोः समुद्धर च मां तत्त्वं क्रोधं न प्रणयं कुरु तुष्टो भव महादेव पाहीन्द्रं शरणागतं महिनिरेश समायाति भारनेत्रसमुद्भव नन्दीश्वर उवाच कित्याकरणगुरुर्वाक्यमवधूतकृति प्रभु उवाच करुणासिन्धुर्भिः सदूतिकृत अवधूत उवाच क्रोधाच मिश्रितं तेजो धारयामि स्वनेत्रतः कथाभिः कञ्चुकं सर्प सन्धते चोज्झितां पुनः नन्दीश्वर उवाच इति श्रुतवचस्तस्य शङ्करस्य बृहस्पतिः उवाच सान्दर्भूयो भयव्याकुलमानसः बृहस्पतिरुवाच हे देव भगवन् भक्ता अनुकम्प्य सदैव हि भक्तवत्सलनामेति स्वां सत्यं कुरु शङ्कर क्षेप्तुमन्यत्र देवेश सुते ज्योतिगुरमर्हसि युद्धर्ता सर्वभक्तानां समुद्धर पुरन्दर नन्दीश्वर उवाच इत्युक्तो गुरुडा रुद्रो भक्तवत्सलनाम प्रत्युवाच प्रसन्नात्व सूरेद्यं प्रणतार्थिः रुद्रो उवाच प्रतस्तेऽहं सुराचार्य ददामि वरमुत्तमम् इन्द्रस्य जीवदानेन जीवेति त्वं प्रधां व्रज समुद्भूतो नलोयोऽयं पहालनेत्रसुरासः एनं त्यक्षाम्यहं दूरे यथेन्द्रं नैव पीडयते नन्दीश्वर उवाच इत्युक्त्वा सकरे धृत्वा सुतेजो नलमद्भुतं पहालनेत्रसमुद्भूतं प्राक्षिपल्लवणाम्भसि अथो शिवस्य तत्तेजो भालनेत्रसमुद्भवं क्षिप्तं च लवणं बहुदौ सद्यो बालो बभूवः स जलन्धरनामाभूत सिन्धुपुत्रसुरेश्वर तं जगानमहेशानो देव प्रार्थनया प्रभु इत्थं कृत्वा सुचरितं शङ्करो लोकशङ्कर अवधूतस्वरूपेण ततस्तान्तरहितो भवते बभूवु सकला देव सुखिनः सात् निर्भयाः गुरुशक्रो भयान्मुक्तौ जग्मतु सुखमुत्तमं यदर्थे गमनोद्युक्तौ दर्शनं प्राप्य तस्य तौ कृतार्थौ गुरुशक्रौ हि स्वस्थानं जग्मतुर्मुदा अवधूतेश्वराहो वतारस्ते कथितो मया परमेशस्य परमानन्ददः कालदण्डदः इदमाख्यानमनगमिष्यं स्वर्गमेव च भुक्तिमुक्तिप्रदं दिव्यं सर्वकामफलप्रदं य इदं शृणुयान्नितं श्रावेदवा समाहितः इह सर्वसुखं मुक्त्वा सोल्ते शिवगतिं लभिष्यति श्री शिवमहापुराणे तृतीयायां सत्रसंहितायां नन्दीश्वर सनत्कुमार संवादे अवधूतेश्वर शिवावतार चरित्रवर्णनं नाम त्रिंशोपारायण श्रीहरे नमः। मन्दारमाला कुलितालकाय कपालमालाङ्गतशेखराय दिव्याम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय अथैकत्रिंशोत्सवः नन्दीश्वर उवाच अथावाक्यमुने श्रेष्ठः सम्मुत्सृडवावतारकं शुभक्तदया विप्रनारिसन्देहभञ्जकम् आसीत् सत्यरथो नाम्ना विदर्भविषये नृपः धर्मात्मा सत्यशीलः च महाशैव जनप्रिय तस्य राज्ञः सुधर्मेण महिं पालयतो मुने महान् कालव्यतीयाय सुखेन शिवधर्मतः कदाचित् तस्य राज्ञस्तु साल्वैश्च पुररोधिभिः महान् रणो बभूवात बहुसैन्यर्बलोद्धतैः
सवितरवनिपः कृत्वा सार्धं तरिदारुणं रणं प्रणष्टुर्बलः साल्वर्निहत उदैवयो गतः तस्मिन् नृपे हते युद्धे साल्वैस्तु भयविह्वलाः सैनिकात् शेषाश्च मन्त्रिभिः सह दुद्रुभु अथ तस्य महाराज्ञे रात्रौ स्वव्रतो मुनिः समृद्धा रिपुभिर्यत्नादन्तर्पत्नी बहिर्ययौ निर्गता सुखसन्तप्ता सा राजमहिषी शनैः प्राचीं दिशं ययौ दूरं स्मरन्ती सपदाम्बुजम् अथ प्रभाति साराज्ञी तदर्श विमलं सरः अतीतदूरमध्वानं दयया शङ्करसहि तत्रागत्य प्रिया राज्ञः सन्तप्ता सुकुमारिणी निवासार्थं सरस्तीरे छायावृक्षमुपाश्रयत तत्र दैववसाद्राज्ञी मुहूर्ते सद्गुणान्विते असूततनयं दिव्यं सर्वलक्षणलक्षणम् अथ तज्जननीं दैवात्रिसीतापि नृपाङ्गना स्वरूपतीर्णपानार्थं ग्रस्तग्राहेण पातसी ससुतो जातमात्रस्तु क्षुत्पिपासार्धितो वृषं रुरोदत सरस्तीरे विनष्टपितृमातृकः तस्मिन् बले क्रन्दमाने जातमातृसुते मुनिः कृपानुतमहेश्वभूदन्तर्यामि सरक्षकः प्रेरिता मनसा काचिद्दिशेन त्रासहारिणा अकस्मादागता तत्र भ्रमन्ति भक्षजीविनी सात्वैकहायनं बालं वहन्ति विधवा जनम् अनाथमेकं क्रन्दन्तं शिशुं तत्र ददर्शः सा दृष्ट्वा तत्र तं बालं बले निर्मनुजय मुनिः विस्मिता ते द्विजस्त्री सा चिन्तितं हृदये बहु अहो सुमहदाश्चर्यमिदं दृष्ट्वा मयाधुना असम्भाव्यमकथ्यं च सर्वथा मनसा गिरा अनेच्छन्नाभिलालोऽयं रसायं केवलं शिशु शेते मातृविहीनः स क्रन्दस्तेजस्विनाम्बरः अस्य पित्रादयः केऽपि न सन्ति सहायिनः कारणं किं बभूवात ह्यैहो याहो दैवबलं महत् न जाने कस्य पुत्रोऽयमस्य ज्ञातात्र कूपिना यतः पृच्छाम्यस्य जन्म जाता च करुणामयी इच्छाम्येनं पोषितुं हि बालमौरसपुत्रवत् सम्भ्रष्टुं न च ज्ञात्वा कुलजन्मादिता सविनन्ति सुरवाच इति सञ्चिन्त्यमानायं तस्य मे प्रवरस्त्रियं कृपां चकार महतीं शङ्करो भक्तवत्सलः दद्रेभित्स्वरूपं हि महालीलो महेश्वर सर्वथा सुख भक्तसुखदो निरुपाधि स्वयं सदा तत्र जगाम सहसा सभिक्षु परमेश्वर यत्र अस्ति सन्देहवती द्विजा स्त्री ज्ञातुमिच्छति भिक्षुवर्यस्वरूपो सा विज्ञातगतिः प्रभु तामाह विप्रवनिताभ्यस्य करुणानिधि भिक्षुवर्य उवाच सन्देहं कुरुनो चित्ते विप्रभामिनिमाखिद रक्षैनं बालकं प्रेत्य सुपवित्रं स्वपुत्रकमनेन शुश्रूषया प्राप्स्येन चिरात् परां पुष्णेः सर्वथा एरमहतेन स्विनं सुमनन्दीश्वरवाच इत्युक्तवन्तं तं भिक्षुस्वरूपं करुणानिर्मिसाभे प्रवनिता सम्मं प्रत्यप्रचसादरं विप्रवनितो वाच तुदाज्ञयैनं बालमिव रक्षिष्यामि स्वपुत्रपदे भोक्ष्यामि नात्र सन्देहो मद्भाग्यात्वमिह गतः तथापि ज्ञातुमिच्छामि विशेषेण तु तत्त्वतः कूयं कस्य सुतस्सायं कस्त्वमत्र समागतः मुहुर्मम समायाति ज्ञानमित्युपर प्रभुत्वं शिवकरुणा सिन्धुस्तुतभक्तोऽयं शिशुपुरा केनचित् कर्मदोषेण सम्प्राप्तोऽयं न सामिमं तद्भुक्त्वा परमं श्रेयः प्राप्स्यते त्वदनुग्रहात् त्वन्मायैव साहं मयि मार्गभ्रष्टविमोहिता आगता प्रेषिता त्वत्तो ह्यस्य रक्षणहेतुधनन्दीश्वरोवाच इति तद्दर्शनप्राप्तविज्ञानां विप्रकामिनीं यातु कामां विशेषेण प्रोचे भिक्षुतनु शिवः भिक्षुवर्यवाच शृणुप्रेत्या विप्रपत्नी बालस्यास्य पुरे हितं सर्वमन्येषु प्रेत्या वक्षते त्वत्तो नगेषु तो विदर्भराजस्य शिवभक्तस्य धीमतः अयं सत्यरथस्यैव स्वधर्मनिरतस्य हि शृणु सत्यरथो राजा हतसाल्वैरणे परितपतलीनि शिशुव्यग्रानिधेयौ स्वगृहाद्रुतम् असूततनयं चैनं समायाता प्रगृत्रैः सरोवतीर्णतृषया ग्रस्ताग्राहेण दैवतनतिस्रोवासीत् तस्य समुत्पत्तिं तत्पितुः सङ्गरे स्मृतिं तन्मातृमरणं ग्राहात् सर्वं तस्य लेभेद अथ सा ब्राह्मणी चैव विस्मितातिमुनीश्वर पुनः पप्रच्छतं भिक्षुं ज्ञानिनं सिद्धरूपकं ब्राह्मण्युवाच स राज्ञो स पिता भिक्षो भर भोगान्तरे बहिः कस्माच्छाल्वैः स्वरिपुभिः स्वल्पे है सविघातिता कस्मात् शिशुरमाता ग्राहेणा सुभक्षिता कस्मादनाथोऽयं जातो विबन्धुस्सैव धर्मतः कस्मात् सुतममापीह सुदरिद्रो हि भिक्षुकः भवेत् कथं सुखं भिक्षु पुत्रयोरनयोर्वद नन्दीश्वरोवाच इति तस्यावतः श्रुतः स भिक्षु परमेश्वरः विप्रपत्न्या प्रसन्नात्मं प्रोवाच विहसं सदाम्
भिक्षुवर्य उवाच विप्रपत्नीविशेषेण सर्वप्रश्नान् वदामि ते शृणुतं सावधानेन चरित्रमिदमुत्तमम् अमुष्य बालस्य पिता स विदर्भमहीपति पूर्वजन्मनि पाण्ड्योऽसौ बभूव नृपसत्तमः सैव नृपतिर्धर्मात् पालयन्निखिलां महीं सुप्रजां रञ्जयामास सर्वपद्रवनाशन कदाचित् स हि सर्वेषां प्रदोषे पर्यपूजयत् त्रयोदशं निराहारो दिवानक्तव्रती शिवं तस्य पूजयत समं प्रदोषे गिरिसंरतिः महान् शब्दोपभूवात् विकटास्त्रवथा पुरी तमाकर्ण्यवरभं सुत राजा त्यक्तशिवासनः रिप्वागमनसङ्कातो निर्यौनभवनात् बहिः एतस्मिन्नेव काले तु तस्यामात्युमहाबली गृहीतशत्रुसामन्तो राजन्तीकमुपाययौ तं दृष्ट्वा शत्रुसामन्तं महाक्रोधेन विह्वलः अविचार्य वृषन्तस्य शिरसेदमकारयते असमाप्य स पूजां तामसूचननष्टधीर्नृपः रात्रौ चकार सुप्रीत्या भोजनं नष्टमङ्गलः विदर्भे भो भवद्राजा जन्मनीह शिवव्रति शिवार्चनान्तरायण परिर्भोगान्तरे हतः तत्पिता यः पूर्वभवे स्वस्मिन् जन्मनि तच्छ्रुतः अहमेव हतैश्वर्य शिवपूजाव्यतिक्रमात् अस्य माता पुनर्भवे सपत्नीं छद्मना हरते भक्षिता तेन पापेन ग्राहेणास्मिन् भवे सा एषा प्रवृत्तिरेतेषा भवत्यै परिकीर्तिता अनर्चिता शिवा भक्त्या प्राप्नुवन्ति दरिद्रताम् एष ते तनया पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिग्रहर्भयो निलेन यज्ञादेशकर्मभिः अतो दारिद्र्यमापन्नपुत्रस्ते द्विजभाविनि तद्दोषपरिहारार्थं शरणं शङ्करं व्रजयिताभ्यं खलु बालाभ्यं शिवपूजा विधीयताम् उपवीतानन्तरं हि शिवश्रेयकरी सती नन्दिस्रोवाच इति तामुपदिश्याथ भिक्षुवर्यतनुः शिवस्वरूपं दर्शयामास परमं भक्तवत्सलः अथ सा विप्रवलिता ज्ञात्वा तं शङ्करं ब्रह्म सुप्रणम्य हि तुष्टाव प्रेम्णा गदगदया गिरा ततः स भगवान् समुद्रहित भिक्षुतनुर्धृतं पश्यन्त्यपि प्रपत्न्यास्तु तत्रैवान्तरधीयत अथ तस्मिन् गते भिक्षौ विश्रब्धा ब्राह्मणी च सा तमर्भकं समादाय सस्वपुत्रगृहं ययौ एकचक्राह्वये रम्ये ग्राम्ये कृतनिकेतनः स्वपुत्रं राजपुत्रं च वरान्नैस्य व्यवर्धयत् ब्राह्मणे कृतसंस्कारौ कृतोपनयनौ ततौ ववृधाति स्वगेहे च शिवपूजन तत्परौ तौ साण्डिल्यमनुमुनेस्तात् निदेशान्नियमस्थितौ प्रदोषे चक्रदोषं पूजां कृत्वा व्रतं शुभं कदाचित् द्विजपुत्रेण विनाशो राजनन्दनः नद्यां स्नातुं गतः प्राप निदानकालसंवरम् एवं पूजयतो शम्भुराजद्विजकुमारयोः सुखेनैव व्यतीयाय तयोर्मासचतुष्टयम् एवमर्चयतो शम्भुं भूयो विपरया मुदा संवत्सरो व्यतीयाय तस्मिन्नेव तयोर्गृहे संवत्सरे व्यतिक्रान्ते स राजतनयो मुने गत्वा वनान्ति विप्रेण शिवस्यानुग्रहाद् विभो अकस्मादागतां तत्र दत्तां तज्जनकेन विवाह्य गन्धर्वसुतां चक्रराजमकण्टकं या विप्रवणिता पूर्वं तामपुष्णात् स्वपुत्रवत् सैव माता भवतस्य सभ्राता द्विजनन्दन इत्थमाराध्य देवेशं धर्मगुप्ता वै सवै विदर्भविषयैराज्ञा तया भोगं चकार भिक्षुवर्यावतारस्य वर्णितः समयाधुना शिवस्य धर्मगुप्ता भुव नृपबालसुखप्रदा एतदाख्यानमनघं पवित्रं पावनं महद्धर्मार्थकाममोक्षाणं साधनं सर्वकामदम् एतत्रणुयन्नितं श्रावेद्वा समाहितः स भुक्त्वेहाखिलान् कामन् शृण्वते शिवपुरं व्रजते श्रीशिवमाभ्रणत्यं स्वरतसमितां भिक्षुवर्याः शिवावतार चरित्रवर्णनं नामैकत्रिंशोपारायण श्रीहरे नमः मन्दारमाला कुलितालकायै कपालमालाङ्गतशेखराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय नमः शिवायै च नमः शिवाय साम्ब सदाशिव भगवान् को जय हो जय जय श्री राम। ओम यदक्षरं पदं भ्रष्टं मात्राहीनं च यद् तत्र पंचमतां देव प्रसीद परमेश्वर तप तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव।